अथ चतुस्त्रिंशोऽध्यायः। ॐ देवसवितः प्रसूवयज्ञम् प्रसूवयज्ञपातिम् भगाय दिव्यो गन्धर्वः केतपोः केतन्नः पुनातु वाचस्पतिर्वाचन्नः स्वदतु तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् विश्वानि देवसवितद्दुरितानि परा आसु वा यद्भद्रम् तन्न आसु वा विभक्तारग्रहवामहे वसोश्चित्रस्य राधसः सवितारम् द्विचक्षसम् ब्रह्माणे ब्राह्मणम् क्षत्राय राजन्यम् वरद्भ्यो वैश्यम् तपासे शूद्रम् तमासे तस्कारम् नारकाय वीरहनम् पाप्मने क्लीबमाक्रयाय अयोगूम् कामाय भुग्श्चलोमतिकृष्टाय मागधम् वृत्ताय सूतम् गीताय शैलोषम् धर्माय सभासरम् नरिष्ठायै विमलम् धर्माय रेभग्रहसाय कारीमानन्दाय स्त्रीशखम् प्रमदे कुमारी पुत्रम् मेधायै रथकारम् धैर्याय तक्षारम् प्रपासे कौलालम् मायायै कर्मारग्रूपाय मणिकारग्रशुभेवपग्रसारव्यायाशुकारग्रहेत्यैधानुष्कारम् कर्मणेज्याकारम् जिष्टाय रज्जुसर्जम् मृत्यवे मृगयुमन्ताकायश्वनिनम् नदेभ्यः पौञ्जिष्टमृक्षीकाभ्यो नैषादम् पुरुषम् व्याघ्राय दुर्मदम् गन्धर्वाप्सरोभ्यो व्रात्यम् प्रयुभ्य उन्मत्तग्सर्पदेव जनेभ्यो प्रातिपदमयेभ्यः कितवमीर्यताया अकीतवम् पिशाचेभ्यो विदलकारीया तुधानेभ्यः कण्टकीकारीम् सन्धये जालङ्गेघायोपपतिमात्यै परिवित्तन्निरृत्यै परिविविदानमराध्यायेदिशुपतिम् निष्कृत्यैवे संज्ञानाय स्मरकारीम् प्रकामोद्यायोपसतम् वर्णायानुरुदम् बलायोपदाम् उत्सारेभ्यः कुब्जम् प्रमुदे वामनम् द्वाद्भ्यः सामग्रस्वप्नायान्धमधम् मायवधिरम् पवित्राय विषजम् प्रज्ञानाय नक्षत्रदर्शमा शिक्षायै प्रश्निनामुपशिक्षाया अभिप्रश्निनम् मर्यादायै प्रश्नविवाकम् अन्मेभ्यो हस्तिपञ्जवाया स्वपम् पुष्ट्यै गोपालम् वीर्याया विपालम् तेजसेजपालमिरायै कीनासम् कीलालाय सुराकारम् भद्राय गृहपग्श्रेयसे वित्तधमाध्यक्षायानुक्षत्रारम् ीदार्वाहारम् प्रभायाग्नेदम् रत्नस्य विष्टपायाभिषेक्तारम् वैशिष्टाय नाकाय परिवेष्टारम् देवलोकाय भेषितारम् मनुष्यलोकाय प्रकरितारग्रे सर्वेभ्यो लोकेभ्यामुपसेक्तारमवारित्यैपमन्थितारम् मेधाय वासपल्पूलीम् प्रकामाय रजयित्रीम् हृदये यस्तेन हृदयम् वैराहत्याय पिशूनम् विविक्तेय क्षत्तारमोपद्रष्ट्यायानुक्षत्तारम् बलायानुचरम् भूम्ने पारिष्कन्दम् प्रियाय प्रियवादिनमरिष्ट्यास्वसादग्गः स्वर्गाय लोकाय भागदुगम् वरिषिष्ठाय नाकाय परिभेष्टारम्
मन्यवेयस्तापं क्रोधाय निसरंयोगाय योक्त्वार्ग्रे शोकाय विसर्तारं क्षेमाय विभोक्त्वारामुत्कूलनिकूलेभ्यस्तृष्टिनम् बपुषेमानस्कृतज्ञशीलायाञ्जनीकारीन्निरृत्तेकोशकारीयमायासू यमायमसुमथर्वभ्यो वातोकाग्रसंवत्सराय पर्यायिनीम् परिवत्सराया बीजातामिदावत्सरायातीर्त्वारीमिद्वत्सराया तिष्कद्वारीम् वत्सराय विजज्जराग्रसंवत्सराय पलिक्मी मृगुभ्यो आदिनसन्दग्रसाद्येभ्यश्चर्मम्नम् सरोभ्यो दैवरमुपस्तावाराभ्यो दासम् वैसन्ताभ्यो वैन्दन्नड्वराभ्यः सौष्कालम् पाराय मार्गारमवाराय केवर्तम् तीर्थेभ्य आम्बम् विशामेभ्यो मैनालम् स्वनेभ्यः पर्णगङ्गुहाभ्यः किरातग्रेसानभ्यो जम्भाकम् पर्वतेभ्यः किम् पूरुषम् बीभत्सायी पौल्कसंवर्णाय हिरण्यकारम् तुलायै वाणिजम् पश्चादोषाय ग्लाविनम् विश्वेभ्यो भूतेभ्यस्विद्मलम् भूत्यै जागरणमभूत्यै स्वपनमार्त्यै जनवादिनम् विद्या अपल्पग्सराय प्रच्छिदम् अक्षराजाय कितवम् कृताय आदिनवदर्शन्त्रेता आयै कल्पिनम् द्वापरायाधिकल्पिनामास्कन्दाय सभास्थानम् मृत्यवे गो यच्छमन्ताकाय गोघातम् श्रुते योगाम् विकृन्तम् तम् भिक्षामानमुपतिष्ठाति दुष्कृताय चराकाचार्यम् पाप्मने शैलकम् प्रतिश्रुत्काया अर्तनम् घोषाय भषमन्ताय बहुवादिनामनन्ताय मूकग्शब्दायालम्बराघातम् महासेवीना वादम् क्रोशाय तूनवध्वमावरस्पराय सङ्खध्वम् वनाय वनपमन्यतो अरण्याय दावपम् नर्माय पुग्गश्चलोग्रहसाय कारीयादशेषा बल्याम् रामन्यङ्गनकमभिक्रोशकन्तान् महसे वीणावादम् पा निघ्नन्तो न बध्वन्तान् नृत्ताय आनन्दाय तलवम् अग्नये पीवानम् पृथिव्यै पीठसत्विनम् वायवे चाण्डालमन्तरिक्षाय वग्सनत्तिनम् दिवे खालतिग्गे सूर्याय हर्यक्षम् नक्षत्रेभ्यः किन्विरम् चन्द्रमासे किला समह्ने शुक्लम् पिङ्गाक्षग्गे रात्रि कृष्णम् पिङ्गाक्षम् अथैता नष्टौ विरूपानालभतेति शुक्लम् चाति कृष्णम् चाति दीर्घम् चाति ह्रस्वम् च अतिस्थूलम् चाति कृशम् चाति कूल्बम् चाति लोमसम् चाशूद्रा ब्राह्मणास्ते प्राजापत्याः मागधः पुग्रश्चले क्लीवः कीतवो शूद्रा अब्राह्मणास्ते प्राजापत्याः ॐ इति चतुस्त्रिंशोऽध्यायः।